ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मर्त्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्।